ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः। वरवरद सर्वजनं मे वशमानय स्वाहा। ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः। शिवशक्त्यैकरूपिण्यै ॐ नमः शिवाय। ॐ श्रीगुरुभ्यो नमः। मोगिलचल्लवेणुगोपालदत्तात्रेय स्वामिने नमः। ओम श्री गोमातायै नमः। ओम गोमातायै नमः। ओम श्री गोमातायै नमः। श्री गोमाता प्रार्थना। नमो गोभ्यः प्रेमतेभ्यः सौराभेयेभ्य एव च। नमो ब्रह्मनुताभ्यश्च पवित्राभ्यो नमो नमः। गावो ममाग्रतः सन्तो गावो मे सन्तु पृष्ठतः। गावो मे हृदये नित्यं गवां मध्ये वसाम्यहम्। सर्वदेवमये देवी सर्वदेवैरलङ्कृते मातर्नमाभिलषितं सफलं कुरु वन्दिनी। नमो गोभ्यः श्रीमतेभ्यः सौराभेयेभ्य एव च। नमो ब्रह्मनुताभ्यश्च पवित्राभ्यो नमो नमः। गावो ममाग्रतः सन्तु गावो मे सन्तु पृष्ठतः। गावो मे हृदये नित्यं गवां मध्ये वसाम्यहम्। सर्वदेवमये देवी सर्वदेवैरलङ्कृते मातर्नमाभिलषितं सफलं कुरु वन्दिनी। नमो गोभ्यः श्रीमतेभ्यः औराभेयेभ्य एव च। नमो ब्रह्मनुताभ्यश्च पवित्राभ्यो नमो नमः। गावो ममाग्रतः सन्तो गावो मे सन्तु पृष्ठतः। गावो मे हृदये नित्यं गवां मध्ये वसाम्यहम्। सर्वदेवमये देवी सर्वदेवैरलङ्कृते मातर्नमाभिलषितं सफलं कुरु वन्दिनी। नमो गोभ्यः श्रीमतेभ्यः सौराभेयेभ्य एव च। नमो ब्रह्मनुताभ्यश्च पवित्राभ्यो नमो नमः। गावो ममाग्रतः सन्तो गावो मे सन्तु पृष्ठतः। गावो मे हृदये नित्यं गवां मध्ये वसाम्यहम्। सर्वदेवमये देवी सर्वदेवैरलङ्कृते मातर्नमाभिलषितं सफलं कुरु वन्दिनी। नमो गोभ्यः श्रीमतेभ्यः सौराभेयेभ्य एव च। नमो ब्रह्मनुताभ्यश्च पवित्राभ्यो नमो नमः। गावो ममाग्रतः सन्तु गावो मे सन्तु पृष्ठतः। गावो मे हृदये नित्यं गवां मध्ये वसाम्यहम्। सर्वदेवमये देवी सर्वदेवैरलङ्कृते मातर्नमाभिलषितं सफलं कुरु वन्दिनी। नमो गोभ्यः श्रीमतेभ्यः सौराभेयेभ्य एव च। नमो ब्रह्मनुताभ्यश्च पवित्राभ्यो नमो नमः। गावो ममाग्रतः सन्तो गावो मे सन्तु पृष्ठतः। गावो मे हृदये नित्यं गवां मध्ये वसाम्यहम्। सर्वदेवमये देवी सर्वदेवैरलङ्कृते मातर्नमाभिलषितं सफलं कुरु वन्दिनी। नमो गोभ्यः श्रीमतेभ्यः
सौराभेयेभ्य एव च नमो ब्रह्मनुताभ्यश्च पवित्राभ्यो नमो नमः गावो ममाग्रतः सन्तो गावो मे सन्तु पृष्ठतः गावो मे हृदये नित्यं गवां मध्ये वसाम्यहं सर्वदेवमये देवी सर्वदेवैरलङ्कृते मातर्नमाभिलषितं सफलं कुर्वन्दिने नमो गोभ्यः श्रीमतेभ्यः सौराभेयीभ्य एव च नमो ब्रह्मानुताभ्यश्च पवित्राभ्यो नमो नमः गावो ममाग्रतः सन्तो गावो मे सन्तु पृष्ठतः गावो मे हृदये नित्यं गवां मध्ये वसाम्यहं सर्वदेवमये देवी सर्वदेवैरलङ्कृते मातर्नमाभिलषितं सफलं कुरु वन्दिनीं नमो गोभ्यः श्रीमतेभ्यः सौराभेयेभ्य एव च नमो ब्रह्मनुताभ्यश्च पवित्राभ्यो नमो नमः गावो ममाग्रतः सन्तो गावो मे सन्तु पृष्ठतः गावो मे हृदये नित्यं गावां मध्ये वसाम्यहं सर्वदेवमये देवी सर्वदेवैरलङ्कृते मातर्नमाभिलषितं सफलं कुरु वन्दिनी नमो गोभ्यः श्रीमतेभ्यः सौराभेभ्य एव च नमो ब्रह्मनुताभ्यश्च पवित्राभ्यो नमो नमः गावो ममाग्रतः सन्तो गावो मे सन्तु पृष्ठतः गावो मे हृदये नित्यं गावां मध्ये वसाम्यहं सर्वदेवमये देवी सर्वदेवैरलङ्कृते मातर्नमाभिलषितं सफलं कुरु वन्दिनी जय गोमाता जय जय गोमाता लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु ओम शांति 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 स्वस्ति।